सप्तपञ्चाशं संभाषणं क्षम्यताम् हो हो भवान् वा आगच्छतु आगच्छतु आम अहमेव माम् कः इति चिन्तितवती भवती भवन्तं एकः महावार जारह इति चिन्तितवती निशब्दं अकस्मात् भवान्

एवं विनोदशीलः इत्येव मम गृहे भवान् बहुप्रियः अभवत् परम् भवतः अहङ्कारः गर्वः अग्रजे अद्य भवत्याः किम् अभवत् पदे पदे कुपिता भवति खलु सत्यं भोः अग्रजा इति आवृत्तः इति वा भवतः प्रीति अस्ति वा